वंदे संस्कृत मातरम् सर्वेभ्यः सुप्रभातम् स्वस्तिश्री शुभकृत्नाम संवत्सरस्य भाद्रपद बहुला प्रथमायाः आदिवासरस्य तदनु द्वाविंशत्युत्तर द्विसहस्रतम वर्षस्य सेप्टेम्बर् एकादश दिनाङ्कस्य वार्तासु भवतां सर्वेषां हार्दं स्वागतम्। प्रवाचिका विशालाक्षी, वार्ता संपादकः सामलमोहनः। अद्यतन वार्ताः। लेबनान देशस्य हसन डावी नामनः बालकः केवलं चतुर्निमेषेषु एव पञ्चनवत्यधिक एकशत देशानां राष्ट्रीय पताकाः अभिज्ञाय ह्यः गिन्निस् पुस्तके विशेष स्थानं स्थादितवान्। भारतस्य राजधान्यां देहल्यां इंडिया गेट समीपे परह्यः रात्रौ नववादने सार्ध द्विशत ड्रोन यंत्रैः आकाशे नेताजी चित्रं दश निमेषाः यावत् प्रदर्शितम् आसीत्। अस्मिन् समये जनाः सोत्साहेन एतत् संवीक्ष्य सानन्दं प्रकटितवन्तः इति। केंद्र गृहमंत्री श्रीमान् अमित शाह महोदयः ह्यः राजस्थान राज्यस्य भारत पाक सीमायां तनोट मंदिर पर्यटक केंद्रस्य निर्माणाय मूलशिलां स्थापितवान् आसीत्। एतदर्थं केंद्र सर्वकारः सप्तदश कोटि रूप्यकाणि व्ययीकरोति इति। कर्नाटक राज्यस्य हसन नगरस्य एकस्य सामान्य सेवकस्य पुत्री चंदना बेंगलुरु कृषि विद्यालये स्नातक विद्यायां उत्तम प्रतिभां प्रदर्श्य परह्यः विश्वविद्यालयस्य षड् पञ्चाशत्तम स्नातकोत्सवे राज्यपालस्य थावरचंद गहलोत महोदयस्य स्वहस्ताभ्यां एकादश स्वर्णपदकानि प्राप्तवती। आंध्र प्रदेशस्य विजयनगरं मर्रिवलसा ग्रामस्य एका युवती विशाखानगरे परीक्षां लेखितुं ह्यः स्वस्य सोदरयोः साहाय्येन अतिवृष्टिकारणेन भयानकरूपेण प्रवहन्तीं चंपावती नदीं पारयित्वा परीक्षाकेन्द्रं प्राप्तवती। तेलंगाणायाः भाग्यनगरे गणेश निमज्जनोत्सवस्य अवसरे परह्यः एकस्मिन् दिने एव चतुर्लक्ष जनाः मेट्रो रैल्यानैः प्रयाणं कृतवन्तः। तथैव आल्वाल कानाजीगूड मरकत गणेश लड्डूकस्य सघोष विक्रयणे वेंकटराव महोदयः ह्यः षड्चत्वारिंशत् लक्ष रूप्यकैः लड्डूकं स्वाधीनं कृतवान् इति। गंगासागरे अभिभूतस्य अल्पपीडनस्य कारणेन तेलंगाणायां आगामी दिनत्रयं यावत् अतिवृष्टेः संभावना अस्ति। तथैव अस्मिन् समये शीतलवायवः प्रतिघण्टायां त्रिंशत्तः चत्वारिंशत् किलोमीटर्स् वेगेन प्रसरन्ति इति च पर्यावरणशाखा ह्यः सूचितवती इति वार्ताः। अद्यतनं सुभाषितं। निर्धनोऽपि सदा तुष्टोऽप्यसहायो महाबलः नित्यतृप्तोऽप्यभुञ्जानोऽप्यसमः समदर्शनः। भावः। आत्मज्ञानी निर्धनः चेदपि सदा संतृप्तः भवति। सः असहायः चेदपि महाबलः भवति। सः आत्मरसास्वादनं कुर्वन् अभुञ्जानः अपि नित्यसंतृप्तः भवति। सः सर्वत्र समदर्शनं कुर्वन् असमानः भवति इति।